सताङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभसुतपा पद्मनाभः प्रजापतिः अमृतः सर्वदृक्सिंहः सन्दाता सन्निवाञ्चिरः अयोधुर्दर्शनः शास्ता विश्रुतात्मा सुरार्यः गुरुर्गुरुतमो धाम सत्यसत्यपराक्रमः निमिषो निमिषश्रुतिवाचस्पतिरुदारधीः अग्रणिर्ब्राह्मणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रवर्तनः संवर्तको मन्येरनिलो धरणीधरः सुप्रसादप्रसन्नात्मा विश्वभुग्विश्वभुव्यभुः सत्कर्ता सत्कृतः साधुर्जन्मरुनारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टभृत्युचिः सिद्धार्थसिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टप्रकाशनः ओजस्तेजो द्युतिधरप्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशो भास्करद्युतिः अमृतांशुर्भवो भानु शशबिन्दुः सुरेश्वरः औषधम् जगदस्येतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नरः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिवद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रयुगनन्तयुध इष्टो विशिष्टशिष्टेश्च शिखण्डे नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महेधरः अच्युतप्रतितप्राणप्राणनो वासवानुजः अपान्विधिरधिष्ठानमप्रमत्तप्रतिष्ठितः स्कन्दः स्कन्दधरो धूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानो रादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरशौरिर्गणेश्वरः अनुकूलशतावर्तः पद्मीपद्मनिवेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भशरीरभृतः महर्धिरुद्धोरुद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिज्ञयः निक्षरो लोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमिताशनः उद्भवक्षोभणो देवः श्रीधर्मः परमेश्वरः करणम् कारणम् कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परब्धे परमस्पष्टः तुष्टः पुष्टशुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिपदाम् श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवकृतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुहृदोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानो प्रमाणम् बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूर्धर्मयोगो महामखः नक्षत्रनिर्नक्षत्रे क्षमक्षामः समीहनः यज्ञयुज्यो महेजश्च क्रतुसत्रंसताङ्गतिः सर्वदर्शैभूतात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदः सुमुखः सूक्ष्मः सुघोषः सुपदः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृतः वत्सलो वत्सलो वत्से रत्नगर्भो धरेश्वरः धर्मगुप्धर्मकृद्धर्मे सदसक्षरमक्षरम् अविज्ञातः सहस्रांशुर्विधाता कृतलक्षणः व्यवस्थिते विसत्त्वस्थः सिंहो भूतमहेश्वरः
आदिदेवो महादेवो देवेशो देववृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यपुरातनः शरीरभूतवृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतमः सोमः पुरुषोत्तमः विनयो जय सत्यसन्धो दाशारः सात्वताम् पतिः जीवो विनयता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा महोदतिशयोऽन्तकः अजो महारस्वाभाव्यो हितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्य कृतज्ञो मेदिनीपतिः श्रीपदश्रीदशाध्यक्षो महाशृङ्गकृतान्तकृत महावराहो गोविन्दः सुषेण कनकाङ्गदे गुह्यो कवियो गहनो गुप्तशङ्करकलाधरः मेधाश्वान्तो हितकृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराष्ट्रो महामनाः भगवान् भगहानन्दी वनमाली हलायः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशो दारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरयोनिजः त्रिसामासामगः सामा निर्वाणम् भेषजम् विषम सन्न्यासकृच्छमशान्तो निष्ठा शान्तिपरायण शुभाङ्गशान्तिरस्रष्टा कुमुदकुवलेशयः मोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ते निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षः श्रीवासः श्रीपति श्रीमताम्बरः श्रीधश्रीश श्रीनिवासः श्रीनिधिः श्रीनिभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्यर्तिर्षिन्नसंशयः उदीर्णः सर्वतश्चक्षुरणीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मादर्शदकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो हितविक्रमः कालनेमिहावीरः शौरेशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेव कामपालः कामीकान्तकृतागमः अनिर्देश्य पूर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रम् सुधिस्तोतारणप्रियः पूर्णपूरयः पुण्यपुण्यनिर्धीरनामयः मनोजवस्यतरो वसुनेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गते सत्कृते सत्ता सद्भुव